भगवदेवासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः नमो वासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन् न्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्त्रये अमितकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन् न्वन्त्रये अमितकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः भगवदेवासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगवदेवासुदेवाय धन्वन्त्रये अमितकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन्वन्त्रये अमितकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगवदेवासुदेवाय धन्वन्त्रये अमितकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगवदेवासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः नमो वासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन् न्वन्त्रये अमितकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगव देवासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगवदेवासुदेवाय धन्वन्त्रये अमितकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन् न्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः ॐ नमो वासुदेवाय धन्वन्त्रये अमृतकलसहस्ताय सर्वामयविनाशनाय त्रैलोक्यनादाय श्रीमहाविष्णुवे नमः